कामाक्षी नमः क्रोधसंभवायै नमः अनुग्रहपरायै नमः बुद्धये नमः अनघायै नमः हरिवल्लभायै नमः अशोकायै नमः अमृतायै नमः दीप्तायै नमः लोकशोकविनाशिन्यै नमः धर्मनिलयायै नमः करुणायै नमः लोकमात्रे नमः पद्मप्रियायै नमः पद्महस्तायै नमः पद्माक्षी नमः पद्मसुन्दर्यै नमः पद्मोद्भवायै नमः पद्ममुख्यै नमः पद्मनाभप्रियायै नमः रमायै नमः पद्ममालाधरायै नमः देव्यै नमः पद्मिन्यै नमः पद्मगन्धिन्यै नमः पुण्यगन्धायै नमः सुप्रसन्नायै नमः प्रसादाभिमुख्यै नमः प्रभायै नमः चन्द्रवदनायै नमः चन्द्रायै नमः चन्द्रसहोदर्यै नमः चतुर्भुजायै नमः चन्द्ररूपायै नमः इन्दिरायै नमः इन्दुशीतलायै नमः आह्लादजनन्यै नमः पुष्टै नमः शिवायै नमः शिवगर्यै नमः सत्यै नमः विमलायै नमः विश्वजनन्यै नमः पुष्टै नमः दारिद्र्यनाशिन्यै नमः प्रीतिपुष्करण्यै नमः शान्तायै नमः शुक्लमाल्याम्बरायै नमः श्रियै नमः भास्कर्यै नमः बिल्वलनयायै नमः वरारोहायै नमः यशस्विन्यै नमः वसुन्धरायै नमः उदाराङ्गायै नमः हरिण्यै नमः हेममालिन्यै नमः धनधान्यकर्यै नमः सिद्धये नमः तृणसौम्यायै नमः शुभप्रदायै नमः निरुपवेश्मगदानन्दायै नमः वरलक्ष्मी नमः वसुप्रदायै नमः शुभायै नमः हिरण्यप्राकारायै नमः దేవి నెంబర్ ఉందమ్మా నీకాడ నా పాత ఫోన్లో ఉంది దీంట్లో కొద్ది పసుపు డబ్బాయి అమ్మాయి అన్ని మర్చిపోయి